श्रीवाराही स्तोत्रं नमो सुदेवि वाराहि जय ऐकारस्वरूपिणी जयित्वा भूमिरूपेण नमो भगवतः प्रिये जय गोडासुवाराहि देवि त्वां चाणाम्यहं जय वाराहि विश्वेशी मुख्यार राहि नमख्यार राहि वंदे वा अंधे अंधेरे नम सर्व दुष्ट प्रदुष्टा नमः करी नम जृम्भे जृम्भिरे नमः रुन्थे रुन्धि वन्दे त्वां नमो देवि तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामरे नमः बाह्वासं भकली वन्दे चित्तसम्भीरे नमः चक्षुषम्भि त्वा मोक्ष्या नमो नमः जगसम्भि वन्दे त्वां जिह्नकारिणी सम्भनं गुरुशत्रूणाम् कुरु शत्रु गुरु मे शत्रुनाशनम् शिक्खम वश्यंच कुरते योगने वाचात्मके नमः तथा दुष्टाय रूपेत्वाम चरणं सर्वदा भजे ओ महात्मके पट रूपेना जयद्याना केशिवे देहि मे स वाराहि जगदीश्वरी नमस्तुभ्यां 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 नमस्तु नमो नमः इदमाध्यानस्तोत्रं सर्वपापविनाशनं पठेद्यः सर्वदा भक्त्या पादकै तथा लभन्ते क्षत्रवो नाशं दुःखरोगापमृत्यवः महादायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुया न भयं विद्यते क्वापि सर्वदा विजयो भवे आभिष्ठार्थालभे सर्वान् शरीरीनात्र संवयः इति श्री वाराही स्तोत्रम् संपूर्णम् थैंक यू फॉर वाचिंग